वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां सर्वेभ्यः हार्दं स्वागतं ब्रूमः। मम नाम जय रामकृष्णः इति तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरण विभागे आचार्योऽस्मि। सम्प्रति लघुशब्देन्दुशेखरस्य स्त्रीप्रत्यय प्रकरणम् अवीभाव प्रकरणं च समाश्रित्य दशमं पत्रं प्रवर्तते। तत्र जातेरस्त्री विषयादयोपधात् इति सूत्रार्थसम्बद्धतया द्वितीयः पाठः प्रचलिष्यति। अस्य पाठस्य मुख्याः अंशाः सन्ति यथा प्रस्तावना, उपोद्घातः, चरणवाचकोदाहरण प्रक्रिया, आकृतिग्रहणा इत्येकमेव लक्षणम् इति प्रतिपादनं, तत्र भाष्य प्रामाण्यम्, अस्त्री विषयादिति विशेषण सार्थक्यं, पाठस्य सारः इति। अतीते पाठे अस्यैव सूत्रस्य नाम जातेरस्त्री विषयादयोपधादित सूत्रस्यैव लघुव्याख्यानं कृतम् आदौ। ततः आकृतिग्रहणा जातिः लिंगानाचन सर्वभा सकृदाख्या निर्ग्राह्या गोत्रञ्च चरणैः सह इति त्रिविधं जातिलक्षणं प्रोक्तम्। ततः पश्चात् अपर आह इत्यादिना यदुक्तं प्रादुर्भावविनाशाभ्याम् इति जातेः लक्षणान्तरं विचारितं। गोत्रञ्च चरणैः सह इत्यत्र शास्त्रीयमेव गोत्रं समाश्रियते इति निरूपितं। क्वचित् अनन्तरापत्ये गोत्रत्व व्यवहारः वर्तते इति तु। युवापत्ये तु गोत्रत्वारोपः नास्ति इत्येवमाद्याः अंशाः अतीते पाठे विस्तरेण विचारिताः। सम्प्रति अस्मिन्नपि पाठे एतत् सूत्रार्थविषयः एव अवशिष्टः विचार्यते। चरणवाचकात् ङीष् प्रत्यये उदाहरण प्रदर्शनं नाम गोत्रञ्च चरणैः सह इत्यत्र गोत्रापत्यप्रत्ययान्तस्य चरणवाचकस्य च नाम शाखाध्येतृवाचनस्य जातित्वमुक्तं। तत्र शाखाध्येतृवाची शब्दः यः वर्तते तत्र ङीष् प्रवर्तते इत्यत्र उदाहरणविषये इदानीं विचारः करिष्यते। एवं स्त्रियाः अध्ययनाधिकाराभावेपि तद्वंश्यत्वात् ताच्छब्द्यम् इत्यंशः निरूपयिष्यते। आकृतिग्रहणा इति एकमेव लक्षणं सकृदाख्यात् निर्ग्राह्या इति न पृथक् लक्षणम् इति प्रतिपाद्यते। तटं त्रिषु इति अमरकोशकारस्य प्रमादता इति नागेशोपाध्याय सिद्धान्तः। प्रादुर्भावविनाशाभ्याम् इति जातिलक्षणे कैयटस्य असम्मतिः, किन्तु ऋषिद्वयोक्तलक्षणद्वयप्रामाण्येन तदपि लक्षणं स्वीक्रियते एव इति नागेशोपाध्यायस्य सिद्धान्तः। बलाकाशब्दे प्राप्तस्य ङेशः वारणम्। अन्ते पाठस्य सारः इत्येते अंशाः अस्मिन् पाठे विचारयिष्यन्ते। चरणवाचके उदाहरण प्रक्रिया। अत्र शेखरकाराः जातिकार्यं लभते इति अनेन अस्य अतिदेशत्वं बोधयति। पश्यन्तु, जातिकार्यं स्यात् इति नोक्तं कौमुद्यां। जातिकार्यं लभते इति कथनेन अस्य अतिदेशत्वं बोधयति। कठेन प्रोक्तम् अधीते इति वैशम्पायनान्ते वासित्वात् प्रोक्तार्थनिनेः कठचरका लुक् इति लुक्। अध्येतृणः प्रोक्ता लुक्। बह्व्यः रुचः अध्येतव्याः यस्याः इति विग्रहे ऋक्पोरब्धुः पधामानक्षे इति अप् समासान्तः। स्त्रियाः अध्ययनाभावेपि तद्वंश्यत्वात् ताच्छब्द्यम्
యథా అనధీయానే మాణవకే బ్రాహ్మణీత్యత్ర అపత్యే అణి బ్రాహ్మో జాతౌ ఇత్యుక్తే టిలోపాభావః ఇది శేఖరే పంక్తయః వివరణం ఇదాनीं దీయతే. అపత్యప్రత్యయాంతః శాఖాధ్యేతృవాచీ చ జాతికార్యం లభతే ఇది మూలం. అనేన అతిదేశవచనమిదమితి లభ్యతే. పూర్వమయ ఉక్తం జాతికార్యం లభతే ఇత్యుక్త్యా అతిదేశవచనమిదం. ఉదాహరణం కఠీ. కఠః ఇతి వైశంపాయనస్య శిష్యః. అత్ర కలాపి వైశంపాయనాంతేవాసిభ్యశ్చ ఇది సూత్రేణ నిని ప్రత్యయః క్రియతే కటశబ్దాత్. తతః కఠచరకా లుక్ ఇది సూత్రేణ తస్య నిని ప్రత్యయస్య లుక్. తతః అధ్యేత్రర్థే తదధీతే తద్వేద ఇది అణ్ ప్రత్యయః. తతః ప్రోక్త లుక్ ఇది సూత్రేణ లుక్ భవతి. తదనంతరం పూర్వోక్తయా రీత్యా శాఖాధ్యేతృవాచీ శబ్దః అయం ఇది హేతోః గోత్రంచ చరణైః సహ ఇది జాతిత్వమాదాయ జాతేరస్త్రీ విషయాదయోపధాత్ ఇది సూత్రేణ ङीष् प्रत्ययः ప్రవర్తతే. ఇయమేకా ప్రక్రియ. అనంతరం బహ్వ్యః ऋचः అధ్యేయాः యస్యాः ఇత్యస్మిన్నర్థే బహ్వీ జస్ ऋच జస్ इति स्थिते అనేక మన్యపదార్థే ఇది సూత్రేణ బహువ్రీః సమాసః. స్త్రియా పుంవత్ ఇత్యాదినా సూత్రేణ బహ్వీ ఇత్యత్ర పుంవద్భావే సతి బహు ऋच. అత్ర ఉకారస్య స్థానే యణాదేశే వకారస్య ఇది బహ్వృచ్ ఇతి. ఇదానీం రుక్ పూరబ్ధూః పదామానక్షే ఇది సూత్రం. రుచ్ శబ్దః యత్ర సమాసస్యాంతే శ్రూయతే తతః అప్ ప్రత్యయః ఇతి. తథా చ బహ్వృచ్ ఇత్యత్ర రుచ్ శబ్దః అంతే శ్రూయతే అప్రత్యయ పకారస్య మందలోపే బహ్వృచ్ అబహ్వృచ. ఇదానీం పూర్వోక్తయా రీత్యా అయమపి శాఖాధ్యేతృవాచీ భవతీతి హేతోః అత్ర గోత్రం చరణైః సహ ఇతి జాతిత్వాత్ ङीष् प्रत्यये सति जातेरस्त्री विषय ङीष् प्रत्यये सति बह्वृची इति रूपं सिद्ध्यति. अत्र प्रश्नः पुरा कल्पेषु नारीणां मौञ्जीबन्धनमिष्यते अध्यापनं च वेदानां सावित्री वचनं तथा इति वचनेन पुरा स्त्रीणाम् अध्ययनमासीत्. సంప్రతి తు తాసాం అధ్యయనం నాస్తి. తథా చ కఠీ బహ్వృచీ ఇత్యుదాహరణ దానం కథం వా సంగచ్చతే ఇది ప్రశ్నః ఆశయః. సమాధానం ఉక్తం స్త్రియాః అధ్యయనాధికారాభావేపి భవదుక్తం సత్యం. అధ్యయనాధికారాభావేపి తద్వంశ్యత్వాత్ నామ కఠ వంశే ఏ ఏ పురుషాः ఆసన్ తైః వేదాధ్యయనం కృతమితి హేతోః తద్వంశే భవా ఏష ఇది హేతోః తాచ్ఛబ్ద్యం లభతే. నామ తేషాం వేదాధ్యేతృత్వం వర్తతే ఇత్యుక్తే అస్యాపి తాచ్ఛబ్ద్యం భవతి. అత్ర దృష్టాంతః దత్తః మాణవకే అనధీయానేపి యథా తద్వ్యవహారః తద్వదత్రాపి ఇతి. కశ్చన మాణవకः బాలः తేన వస్తుతः వేదः నాధీతः కింటు లోకే తస్య పితుః అథవా పితామహస్య వా వేదాధ్యయన సంపన్నతాం వీక్ష్య ఏనమపి అవధాని ఇతి వా
घनपाठी इति वा व्यवहारः क्रियते। अतः माणवके अनधीयानेऽपि यथा तद्व्यवहारः वर्तते एवम् अनया स्त्रिया वेदाध्ययन अभावेऽपि तत्र वंशे ये पूर्वजाः तैः अध्ययनं कृतमिति हेतोः तद्वंश्यत्वात् ताच्छब्द्यम् इति। एवं स्थिते ब्रह्मणः अपत्यम् इत्यर्थे अण् प्रत्यये सति जाग्रते श्रूयताम् आदिवृद्धिः क्रियते ब्राह्मण अण्। अत्र ब्रह्मन् क्षन्तव्यं, ब्रह्मन् शब्दात् स्त्रियाम् अण् प्रत्ययः क्रियते ब्रह्मन् अ। नस्तद्धिते इति सूत्रेण टिलोपः प्राप्तः, किन्तु ब्राह्मो जातौ इति निपातनात् अत्र टिलोपो नास्ति। टिलोपाभावे ब्रह्मन् अ आदिवृद्धि ब्राह्मन् अ ब्राह्मण, स्त्रियां ङीष् प्रत्यये सति ब्राह्मणी इत्येवं रीत्या रूपं सिद्ध्यति। परेतु नाम सम्प्रति नागेशोपाध्यायः किं वक्तुम् आरभते इत्युक्ते आकृतिग्रहणाजातिः इत्येकमेव लक्षणं, सकृदाख्यातनिर्ग्राह्या इति तु अपरं लक्षणं नास्ति इति। परेतु आकृतिग्रहणा इत्येव लक्षणम्, आकृतिपदम् उपदेशोपलक्षणम्, आकृतिद्वारा साक्षाद्वा उपदेशेन ग्राह्या जातिः इत्यर्थः। तत्र ईदृशाकारो गौः इत्याकृत्युपदेशग्राह्या गोत्वादिजातिः। अयं ब्राह्मणः इति साक्षादुपदेशग्राह्या ब्राह्मणत्वादिजातिः। यद्वा आकृतिग्रहणं जातिग्राहकोपदेशस्याप्युपलक्षणं लिङ्गानाञ्च न सर्वभाग् इति तत्स्वरूप अनुवादकं तेन शुक्लादिगुणानाम् एकत्वेपि जातित्वाभावः बोधितः। अतएव विशेषणानाञ्चाजातेः इति सूत्रे जातेः आविष्टलिङ्गत्वं भाष्ये उक्तम्। आविष्टलिङ्गत्वं नाम नियतलिङ्गत्वम् इति कैयटः। तच्च प्रायिकम् इति केचित्। भाष्यप्रामाण्यात् जातेः एकशब्दवाच्यायाः न त्रिलिङ्गता तटन्त्रिषु इत्यादिकोशकृतां प्रमादः इत्यन्ये। नाम आकृतिग्रहणाजातिर्लिङ्गानाञ्च न सर्वभा सकृदाख्य निग्राह्य एकमेव जातिलक्षणं। दीक्षितादिभिः किमुक्तम्? आकृतिग्रहणा जातिः इति आद्यं लक्षणं, लिङ्गानाञ्च न सर्वभा सकृदाख्य निग्राह्य द्वितीयं लक्षणम् इत्येवं रीत्या उक्तं। न तथा, इदं सर्वं मिलित्वा एकमेव लक्षणम्। एकमेव लक्षणं कथं ज्ञायते इत्युक्ते भाष्यानुगृहीतोऽयं सिद्धान्तः। इदमेकमेव लक्षणम् इत्यत्र भाष्यं प्रमाणम्। आकृतिः नाम उपदेशः इत्यर्थः। पूर्वमुक्तया रीत्या नाम अवयवसंस्थानम् आकृतिः इति न। किं तर्हि आकृतिर्नाम उपदेशः, न तु अवयवसंस्थानम्। अयञ्च उपदेशः द्विविधः भवति। कथं? साक्षात् आकृतिद्वारा वा साक्षात् उपदेशः आकृतिद्वारा उपदेशः इति। साक्षादुपदेशः जातिग्राहक एव ग्राह्यः, तेन शुक्लादीनां जातित्वं नास्ति। ईदृशाकारः गौः इति आकृत्युपदेशद्वारा गोत्वं जातिः। जाग्रते श्रीता साक्षादुपदेशः जातिग्राहक एव ग्राह्यः, शुक्लादीनां गुणत्वं नास्ति। ईदृशाकारो गौः इति आकृत्युपदेशद्वारा, उपदेशो द्विधा इत्युक्तं, साक्षादुपदेशः आकृतिद्वारा इति। इदानीं गोत्वं जातिः। अयं ब्राह्मणः इति
సాక్షాదుపదేశగ్రాహ్య బ్రాహ్మణత్వాది జాతి. లింగానాచన సర్వభాగ్ ఇది తు జాతిస్వరూప అనువాదకం. ఏతావత ఆకృతిగ్రహణా జాతి ఇత్యేకమేవ లక్షణం. లింగానాచన సర్వభాగ్ సకృదాగ్రాహ్య ఇది యద్వర్తతే జాతిస్వరూపస్య అనువాదకమిదం. అతయేవ నామ శేఖరే అతయేవ ఇత్యుక్తే జాతేః అసర్వలింగత్వాదేవ ఆవిష్టలింగత్వం ఇది. విశేషణానాం చాజాతేః ఇది సూత్రే భాష్యే కయ్యటేన ఉక్తమిదం. కిముక్తం? జాతేః అసర్వలింగత్వాదేవ ఆవిష్టలింగత్వం ఇది. తత్సూత్రార్థః కః? విశేషణానాం చాజాతేః ఇది సూత్రస్య అత్ర కః ప్రసంగః ఇత్యుక్తే లుబర్థస్య విశేషణానామపి తద్వత్ లింగవచనే స్తః జాతిం వర్జయిత్వా ఇది సూత్రార్థः. యథా పంచాలాః రమణీయాః. పంచాలానాం నివాసో జనపదః ఇత్యర్థే పంచాల శబ్దాత్ తస్య నివాసః ఇది సూత్రేణ అణ్ ప్రత్యయే సతి జనపదే లుప్ ఇది సూత్రేణ తస్య అణ్ ప్రత్యయస్య లుప్ లోపః క్రియతే. తతః లుపి యుక్తవద్ వ్యక్తి వచనే ఇది సూత్రానుసారేణ అత్ర యుక్తవద్భావే సతి పంచాలాః ఇది భవతి. జాగ్రత్తగా పశ్యంతు. విగ్రహవాక్యం కథం వర్తతే? పంచాలానాం నివాసః జనపదః. నివాసః జనపదః ఏకవచనాంతం వర్తతే. తథా చ కిం స్యాత్? అణ్ ప్రత్యయే సతి తస్య లుపి సతి పంచాలానాం నివాసో జనపదః పంచాలః ఇది ఏకవచనాంతమేవ స్యాత్. కింటు అత్ర అణ్ ప్రత్యయస్య లుప్ జాతః. తతః యుక్తవద్భావస్య సమాశ్రయణేన లుపి యుక్తవద్ వ్యక్తివచనే ఇది బహువచనాంతమేవ అత్ర భవతి. ఏవం స్థితే తద్విశేషణానామపి యుక్తవద్భావః ఇష్టః. అత్ర జాతేః ఇది కథనేన న కథం విశేషణానాం చ జాతేః పంచాలః జనపదః భవతి. అత్ర న యుక్తవద్భావః. భాష్యే ఆవిష్టలింగా జాతి ఇత్యుక్తం. నామ ఆవిష్టలింగ నిత్యలింగా సాక్షాత్ కయటేన ఉక్తం. తటే అనియతలింగత్వేన జాతిత్వం న స్యాత్ ఇది ప్రాయికమిదం ఇది ప్రాయించః. నాగేశమతే తు తటంత్రిషు ఇది కోశకారాణం ప్రమాద ఏవ. ఏవం స్థితే మహాభాష్యే జాతేః లక్షణాంతరముక్తం. తదిదానీం వివరీయతే. సకృదాఖ్యాత నిర్గ్రాహ్య ఇత్యనేన ఏకత్వమనేకానుగతత్వం చ బోధితం. సకృత్ ఏకవారం క్వచిద్వ్యక్తౌ సాక్షాత్ ఆకృతిద్వారా వా ఉపదిష్టా వ్యక్త్యంతరే గ్రహీతుం శక్య ఇది తదర్థః. గోత్రం చ ఇత్యాది ప్రాగ్వదేవ. అతయేవ ప్రాదుర్భావ వినాశాభ్యాం సత్వస్య యుగపద్గుణైః అసర్వలింగాం బహ్వర్థాం తాం జాతిం కవయో విదుః ఇది లక్షణాంతరం భాష్యే ఉక్తం. సత్వస్య నామ ద్రవ్యస్య ప్రాదుర్భావ వినాశాభ్యాం యా తౌ ప్రాప్నోతి సా జాతిరితి లక్షణం. యావద్ద్రవ్యభావినీ ఇది తదర్థః. అనేన గోత్వ బ్రాహ్మణత్వాద్యోః ఉభయోరపి సంగ్రహః గుణైః యుగపత్ సంబధ్యతే. ఇతః పూర్వమిదమాగతం. యథా నిర్గుణస్య ద్రవ్యస్య నోపలంభః తథా జాతిరహితస్యాపి ద్రవ్యస్య న ఉపలబ్ధిః. ఏతావత ఆకృతిగ్రహణేతి ఏకమేవ జాతిలక్షణం ఇది సిద్ధం. సకృదాఖ్యాత ఇత్యంశస్య ప్రయోజనమిదానీం వర్ణ్యతే. జాతేః ఏకత్వం అనేకానుగతత్వం చ అనేన బోధ్యతే. సకృత్ ఏకవారం క్వచిద్వ్యక్తౌ సాక్షాదాకృతిద్వారా వా
उपदिष्ट व्यक्त्यंतरे ग्रहणयोग्या जातिः अतएव इत्युक्ते इदमेकमेव लक्षणम् इति हेतोः लक्षणान्तरं नाम प्रादुर्भावविनाशाभ्याम् इति लक्षणान्तरं भाष्ये प्रोक्तं सत्वस्य नाम द्रव्यस्य प्रादुर्भावविनाशाभ्यां या तौ प्राप्नोति सा जातिः। अत्र प्रश्नः आत्मनः प्रादुर्भावविनाशो न स्तः कुतः आत्मा नित्यः अतः जातित्वं न स्यात् एतल्लक्षणानुसारेण समाधानम् उच्यते यावद्द्रव्यभाविनी इति तदर्थः अतो न दोषः एवञ्च एतदर्थोपलक्षणं तद्वचनं गोत्वादेः ब्राह्मणत्वादेश्च जातित्वम् अनेन सिद्धम् गुणैः युगपत् नाम एककाले एव द्रव्येण सम्बध्यते यथा गुणरहितं द्रव्यं नोपलभ्यते एवं जातिरहितमपि इति कैयटः स्पष्टमाह। एवं स्थिते इदमेकमेव लक्षणम् इत्यत्र भाष्यप्रामाण्यम् इदं स्वरूपकथनमेव इति नागेशोपाध्यायस्य पङ्क्तयः। अत्र लक्षणे असर्वलिङ्गाम् इत्येतद् मदुक्तार्थमेव न तु लक्षणान्तरम् अनुपयोगात् बह्वर्थाम् इत्युक्ते सर्वव्यक्तिव्यापिनीम् इति अर्थः। एतदेकवाक्यतया पूर्वलक्षणेऽपि मदुक्तव्याख्यैव उचिता अतएव कः पुनरनयोर्जातिलक्षणयोर्विशेषः यथा पूर्वलक्षणं तथा कुमारी भार्य इति भवितव्यं यथोत्तरं लक्षणं तथा कुमार भार्य इति भाष्ये लक्षणम् इत्येकवचनमेव प्रयुक्तम् अतएव आकडारसूत्रशेषे आकृतिग्रहणा जातिः इत्येव उक्तं भाष्ये इत्याहुः। अत्र नागेशोपाध्यायस्य आशयः जातिः गुणैः युगपद्द्रव्येण सम्बध्यते इति न लक्षणबोधकं किन्तु जातेः स्वरूपकथनपरम्। असर्वलिङ्गां बह्वर्थां तां जातिं कवयो विदुः असर्वलिङ्गाम् इत्यनुवादकमेव शुक्लादिगुणानां यावद्द्रव्यभावित्वाभावेन जातित्वा प्रसक्त्या तद्व्यावर्तकतायाः वक्तुम् अशक्यत्वात् वृषलत्वादीनामपि यावद्द्रव्यभावित्वेन पूर्वेणैव जातित्वं सिद्धम्। कारिकायाम् अर्थ इति शब्दः श्रूयते असर्वलिङ्गां बह्वर्थाम् इति अर्थः नाम विषयः इत्यर्थः। अर्थः इति विषयः इति कुत्र वर्तते इति चेत् मेदिनीकोशे वर्तते। कथम् इत्युक्ते अर्थो विषयार्थनयोर्धनकारणवस्तुषु अभिधेये च शब्दानान्निवृत्तौ च प्रयोजने। पश्यन्तु अर्थः इति शब्दः विषयः अर्थनं धनं कारणं वस्तु शब्दानाम् अभिधेय इत्यर्थे निवृत्तिः प्रयोजनम् इत्येतावत्सु अर्थेषु अर्थशब्दः वर्तते इति। अतः असर्वलिङ्गां बह्वर्थाम् इत्यत्र अर्थशब्दः विषयः इत्यर्थबोधकः। नाम समानकालिक बहुव्यक्तिवृत्तिनीम् इत्यर्थः। एकस्मिन्नेव काले बह्वीषु व्यक्तिषु यद्वर्तते स तेन परिमाणभेदेन द्रव्यभेदेपि देवदत्तत्वादीनां न जातित्वम्। एतदेकवाक्यतया पूर्वलक्षणेऽपि एकत्वेन व्याख्यानमेव उचितम्। आकृतिग्रहणे इत्यस्य एकलक्षणत्वे प्रकृतसूत्रस्थं भाष्यं मानम्। अत्र भाष्यग्रन्थः कः
पुनः एतयोर्जातिलक्षणयोर्विशेषः इति शंका कृता। यथा पूर्वं जातिलक्षणं तथा कुमारी भार्यः इति भवितव्यं, यथोत्तरं लक्षणं तथा कुमार भार्य इति भवितव्यम् इति। कौमारम् अयावद्द्रव्य भावे अथापि बाल्यगत सूक्ष्मावयव सन्निवेशस्य सर्वत्र एकजातीयत्वात् कुमारी भार्यः जातित्वमादाय जातेश्च इति पुंवद्भाव निषेधः अत्र क्रियते। अन्यथा अत्र स्त्रियाः पुंवदित्या सूत्रेण पुंवद्भावः स्यात्। उत्तरे लक्षणे तु किं भवति? कौमारं न जातिः। कुतः? असर्वलिङ्गां बह्वर्थाम् इत्येवं रीत्या अयावद्द्रव्यभावित्वात् कौमारं जातिः न भवति। यदा जातिः न भवति जातेश्च इति पुंवद्भावनिषेधो नास्ति। निषेधस्य अभावे स्त्रियाः पुंवद्भाषंस्कादनुसमानाधिकरणे अपूर्णे पर्यादशीदसूत्रेण पुंवद्भावे सति निषेध अभावेन पुंवद्भावे सति कुमारभार्यः इत्येवं रीत्या भवति। लक्षणद्वयत्वे तु यथा पूर्वं जातिलक्षणम् इति एकवचन असङ्गतिः। भाष्ये कथम् उक्तम् इत्युक्ते यथा पूर्वं जातिलक्षणं तथा कुमारी भार्य इति प्राप्नोति इत्यनेन एकवचनं तत्प्रयोगः तत्र दृश्यते। तत् एकवचनम् असङ्गतं स्यात्। एवं स्थिते प्रादुर्भावविनाशाभ्यां सत्त्वस्युगपद्गुणैः असर्वलिङ्गां बह्वर्थां तां जातिं कवयोदिः इति जातिलक्षणं न भाष्यकारसम्मतं। नाम कैयटोपाध्यायस्य आशयः प्रादुर्भावविनाशाभ्याम् इत्यादि यत् जातिलक्षणमुक्तं भाष्यकारसम्मतमिदं न, अत एव अपर आहा इत्युक्तम् इति कैयटः व्याचक्षौ। किन्तु नागेशोपाधि इदं नाङ्गीकरोति। लक्षणद्वय प्रणेतृ ऋषिद्वय प्रामाण्यात् उभयमपि जातिलक्षणं स्वीक्रियते एव। अत एव इतः पूर्वं यथा कुमारी भार्यः कुमारभार्यः तद्वत् युवजानिः इत्यत्र पुंवद्भावः वर्तते। कथम् इत्युक्ते स्त्रियाः इत्यादि सूत्रेण। युवतितरा इत्यत्र तु जातेश्च इति निषेधः अस्ति इति हेतुः पुंवद्भावः नास्ति। अस्त्रीविषयादिति वर्तते सूत्रे, नाम जातेरस्त्रीविषयादयो पदात् तत्र इदानीं तद्विशेषण सार्थक्यं विचार्यते। बलाकेति बलाक अयञ्च बिसकण्ठिका पदवाच्य जाति विशेषणवाची स च बकत्वव्याप्यः अन्यो वा इत्यन्यदेतत्। एतेन बलाङ्कायतीति यौगिकस्य सर्वलिङ्गत्वात् बलाका बकपङ्क्तिः स्यात्, बलाका बिसकण्ठिका, बलाका कामुकी प्रोक्ता, बलाकश्च बको मतः इति कोशे पुंलिङ्गस्याप्यभिधानाच्च नेदं युक्तम् इत्यपास्तम्। जाग्रते श्रीता बलाकत्वव्याप्यः अन्यो वा इत्यन्यत् बलाङ्कायतीति यौगिकस्य सर्वलिङ्गत्वादेव अत्र कोशः प्रमाणम्। बलाका बकपङ्क्तिः स्यात्, बलाका बिसकण्ठिका, नाम बकपङ्क्तिः इत्यस्मिन् अर्थे बलाका स्त्रीलिङ्गशब्दः, बिसकण्ठिका इत्यस्मिन् अर्थे बलाका, कामुकी इत्यस्मिन् अर्थे बलाका, बलाकश्च बको मतः, बकः इत्यस्मिन् अर्थे तु अयं बलाकशब्दः पुंलिङ्गे दर्शितः कोशे। अतः पुंलिङ्गस्याप्यभिधानाच्च नेदं युक्तम् इत्यपास्तम्। नाम अत्र प्रश्नः कः इत्युक्ते
अस्त्री विषयात् इत्युक्तं किल बलाकाशं नित्यस्त्रीलिङ्ग एव इति शङ्का नैव बलाक इति शब्दः पुंलिङ्गेऽप्यस्ति इति हेतोः एतत् कोशप्रामाण्येन पुंलिङ्गेऽप्यस्ति इति हेतोः असर्वलिङ्गत्वम् अत्र भवत्येव अत एव पाककर्ण इति सूत्रं चरितार्थम् तद्धि स्त्री विषयार्थम् अन्यथा तेषामपि यौगिके अर्थे लिंगांतर संभवेन पूर्वेण सिद्धे तद्वैयर्थ्यं स्पष्टमेव कौमुद्याम् अस्त्री विषयात् किं बलाका इत्युक्तम् यः न नित्यस्त्रीलिङ्गः तत्र नङीष् इति बलाका इत्यत्र टावेव इति प्रश्नः अत्र बिसकण्ठिकार्थे बलाका नित्यस्त्रीलिङ्गः किन्तु बलां वृक्षविशेषं कायति इत्यर्थे अस्य स्त्रीलिङ्गत्वेन अस्त्रीविषयत्वाभावेन कथं प्रत्युदाहरणता समाधानं क्रियारूपप्रवृत्तिनिमित्ते सर्वलिङ्गत्वेपि भवदुक्तं सत्यं नाम बलां वृक्षविशेषं कायति अत्र कायति नाम क्रियाप्रवृत्ति तत्र तु सर्वलिङ्गत्वेपि जातिरूपे प्रवृत्तिनिमित्ते तु असर्वलिङ्गत्वेन प्राप्तस्य ङीषः वारणाय तद्विशेषणम् अत एव बलाका बकपङ्क्तिः स्यात् बलाका बिसकण्ठिका बलाका कामुकी प्रोक्ता बलाकस्य बको मतः इति कोशः किं सूचयति अयं बलाक इति शब्दः नानार्थकः इति सूत्रे अस्त्री विषयादित्यस्य निरुक्तार्थकत्वादेव पाककर्ण पर्ण पुष्प फल मूल वालोत्तर पदाच्च इति उत्तरसूत्रं चरितार्थम् स्त्री विषयादपि ङीषर्थं तत् अन्यथा ओदनपाकादीनां यौगिके अर्थे यथा बलां कायति इति तद्रीत्या त्रिषुलिङ्गेषु भवति ओदनं पचति इति तद्रीत्या ओदनपाकादीनां यौगिकार्थे लिङ्गान्तर असम्भवेन जातेरस्त्री विषयादयो वधात्येव सूत्रेण सिद्धे तद्व्यर्थमेव स्यात् किं व्यर्थं स्यात् पाककर्ण पर्ण पुष्प फल मूलवालोत्तर पदाच्च इति सूत्रेण तत्र ओदनपाक इत्यस्मात् ङीष्विधानं व्यर्थमेव स्यात् अतः अस्त्री विषयात् नाम लिङ्गान्तररहित भिन्नात् इत्यर्थे एव तत्सार्थक्यम् अनया रीत्या अस्मिन् पाठे चरणवाचकस्य उदाहरणे प्रक्रिया प्रदर्शनं नाम शाखाध्येतृवाचिनः शब्दस्य विषये प्रक्रिया प्रदर्शनं कुत्र कठी इत्यत्र बहुरुचि इत्यत्र च स्त्रियाः अध्ययनाभावेपि तद्वंश्यत्वात् ताच्छब्दमिति सदृष्टान्तं निरूपणं प्रादुर्भाव विनाशाभ्यामिति लक्षणान्तरे कैयटस्य सम्मतिः नास्ति किन्तु ऋषिद्वयोक्तत्वेन तदपि प्रमाणमेव इति कथनम् अतएव युवशब्दादौ जातिकार्यविकल्पः अस्त्रीविषयादिति पदस्य अर्थविवरणं जातिरूपे प्रवृत्तिनिमित्तैक्ये ङीष् प्रत्ययः भवति इत्येवमाद्याः अंशाः अत्र पाठे विस्तरेण चर्चिताः इति शम्।